श्रीशां सदाशिवेन रुद्राष्टधायी अथ पञ्चमोऽध्यायः। ॐ हरिः ॐ मः ॐ भुः ॐ भुवः ॐ स्वः ॐ नमस्ते रुद्रमन्त उतो देखमनः बाहुभ्यमुततिनः याते रुद्रशिवाः तनुभोरपापाकाशे तया नस्तन्वन् सन्दमयां गिरिशान्तभिः चाकशिः यामेघं गिरिशान्तहस्तवे विभस्तस्वयं शिवां गिरितां तां कुर्मः गुंखिः पुरुखं जगतः शिवनः वीचेः शिवे च वचसा त्वं गिरिसाक्षि वदामसे यथा न सर्वमीज जगतक्षं गुंसुमनः सद अध्योवच दधि वक्त्रो प्रथमो दैवभिषकः इष्या सर्वाजम्भ सर्वाजम्भ जातु धान्योधराचे पराशुयः पराशुः अशो यस्तां वरुणहूतः विभुः सुमङ्गलं जय जयनां गङ्रुद्रा अभीतो दीक्षिस्तः सहस्ताशो बेखं गुंहेणीमहे अशोजो वशपति नीलग्वा विलोकुताउ तेनं गोपादृशदिह मृहे दृशो मुडयांति न नमोस्तु नीलग्वा सहस्राक्षामि ढुके अथो ये अशर्वस्तत्वानहं तेभ्यं प्रमुक्षाशो धन्वानो शत्वामुभ्यो जोरातो जोजां जास्ततः सकवे हस्तैखव परात भगवः भीषण्युधनुः कपर्दिनो विशालः बाणवः उतः अनेशानशं या इखवः आभूरशं निसङ्ग्रधिः याते हेतिर्मृहृष्टं विभूते तनुमतया स्मानं विश्वतस्वं यक्षं परिभुजं परीते धन्वानं हेतिरस्मानं विडक्तुं विश्वतः अथो यशुधिस्तारम् अश्विनं निधेतमः अवतस्वं धनुष गुंगुं सहस्रक्षतु सतिघुम्नेश्वर्यां शालयान्मुख सुवनं भवः नमस्ते आयुधान्ताय भृष्वे उभां मुदतेन हवाहुभ्यां तद्धानमनो मानो महातुमतमानो मानो अभर्कं मानो उक्षितं मानो वधिः पीतरं मोतमातरं मानो प्रियस्तनो रुद्ररिख मानो नस्तु केतने मानो आयुक्षी मानो गोखु मानो अश्वे खुरिरिख मानो विरानः रुद्रभामिनो वधिर्विश्वन्तः सदा मे त्वा हवामहे नमो हिरण्वाहवे सेनाने दिशा च पते नमो वृक्षेभ्यो ऋकेशेव पशूनां पते नो शिष्पिंचराय तुखीमते पतीनां पते नो हरिकेशायो पवित्रीं पुष्टानां पते नो नमो नमो व्याधि नमो व्याधिनी अन्नानां पते नो भवशं हेतं जगतं पते नो रुद्राय ताड़े क्षेत्राणां पते नमो नमो शूत्राय हन्ते वनानां पते नमो नमो अस्थापते भिक्षाणां पते नमो नमो वारिवाष्कृतम् औषधीनां पते नमो मन्त्रेण वाणिजाह्यः कक्षायणं पते नमो नमो उचेरभुखाय कृदान्ते पतीनां पते नो कृतस्नाताय धावते सत्त्वानां पते नमो सहमानाय न्यव्याधिनी अव्याधिनीनां पते नमो निषङ्ग्रे ककुम्भाय स्तेनां पते नमो निचेर्विपरिचय अन्नानां पते नमो वञ्चते परिवञ्चते अस्थायूनां पते नमो निसङ्गडे खूधीमते तरस्काणां पते नमो शिकायुभ्यो जुगागुं तदभ्यमृष्टातां पते नमो शिमं दभ्यं नकरचरतभ्यं विकृतीनां पते नमो नमो नमः ॐ उष्णीक्षीरे गिरिजाय कुलजानां पते नमो नमो ईशूदभ्यं धावयधभ्यो नमो नमो आतः नवानभ्यं प्रतिदधानभ्यश्चो नमो न अयक्षदभ्यं शादभ्यश्चो नमो न विसृजदभ्यवृधयभ्यश्चो नमो नमो श्वपदभ्यं जग्रदभ्यश्चो नमो नमो अशीनेभ्यं शयनेभ्यं अशीनेभ्यश्चो नमो नमो जग्र नमस्ते स्त्रीभ्यो धावोदभ्यश्चो नमो नमो सभाभ्य सभापतिभ्यश्चो नमो नमो श्वेभ्यो अश्वपतिभ्यश्चो नमो नमो आव्यादिनीभ्यो विबन्ध्यान्तिभ्यश्चो नमो नमो गुणाभ्यो गुंहतिभ्यश्चो नमो नमो गणेभ्यो गणपतिभ्यश्चो नमो नमो वातेभ्यो वातपतिभ्यश्चो नमो नमो घृतवशेभ्यो घृतशपतिभ्यश्चो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्चो नमो नमो सेनाभ्यो सेनानीभ्यश्चो नमो नमो रथिभ्यो रथेभ्यश्चो नमो नमो चिताभ्यो संगृताभ्यश्चो नमो नमो महोदभ्यभ्यर्घ्यश्चो नमो नमो नमस्ते क्षरो रथकारेभ्यश्चो नमो नमो कुलालेभ्य कर्मारेभ्यश्चो नमो नमो निषादेभ्यो पूजिष्ठेभ्यश्चो नमो नमो श्वानेभ्यो मृगयुभ्यश्चो नमो नमो श्वभ्य अश्वपतिभ्यश्चो नमो नमो स्वपतिभ्यश्चो नमो नमः ॐ नमो भवाय च रुद्राय च सर्वाय च पशुपते च नमो नीलगिरिवाय च सिद्धिकंठाय च नमो कपर्दिने च व्यापकेश्वाय च सहस्राक्षाय च श्रद्धान्वय च नमो गिरीशाय च शिविष्ठाय च नमो मेघुष्माय च खुद्मते च नमो ह्रस्वाय च वामनाय च नमो बृहत्ते च वर्ष्याय च नमो वृद्धाय च शब्दिने च नमो नवग्राय च पथमाय च नमो आश्वे च चाजुराय च नमो संग्राय च सिंहाय च नमो उम्राय च चावष्ण्याय च नमो नाद्याय च दीप्त्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमो पुरुजाय च परजाय च नमो मध्यमाय च चागल्भ्याय च नमो बुद्ध्याय च नमो सौम्याय च प्रतिशर्याय च नमो यम्याय च क्षेम्याय च नमो शुक्ल्याय च शुक्ल्याय च चावसन्याय च नमो उर्व्याय च खल्याय च नमो वाण्याय च कक्ष्याय च नमो स्वाय च प्रतिश्वाय च नासुषेणाय च आसुरथाय च नमो सुराय च चाभिन्दिने च नमो वल्भिने च कवचिने च नमो वरुणे च वर्धुने च नमो
सूत्राय च सूत्रसेनाय च नमो धूमधुमाय च चाहन्याय च नमो घृष्वे च नमो ओम प्रमीशाय च नमो निषंगड़े चेखुधीमते च नमो नमस्ते क्षणवे चायुधने च नमः स्वायुधाय च सुगंधे च नमो सूत्राय च प्रपतयाय च नमो काट्याय च निप्याय च नमो कुल्याय च सस्याय च नमो नाद्याय च विशांताय च नमो कूप्याय च चावट्याय च नमो विद्याय च चात्प्याय च नमो मेध्याय च बुदिताय च नमो वर्ष्याय च चावर्ष्याय च नमो रेश्म्याय च बाष्प्याय च नमो सौम्याय च रुद्राय च नमो नमस्तामणाय चारुणाय च नमो संगवे च पश्वते च नमो उग्राय च भीमाय च नमो गर्भधाय च दुर्बधाय च नमो हंत्रे च नमो हस्ये च नमो वृक्षेभ्यो ऋकेशेभ्यो नमस्तामणाय शंभवाय च मय भवाय च शंकराय च मस्कराय च शिवाय च शिवतराय च नमो अपार्याय च चापर्याय च नमः प्रक्तरणाय च उक्तराय च तीर्थाय च कुल्याय च नमो शिष्याय च फेन्याय च नमो सिक्ताय प्रभाय च नमो कीगुंशल्याय च क्षण्याय च नमो कपर्दिने च पुलस्याय च नमो रस्याय च प्रवत्याय च नमो वाज्याय च गोष्ठ्याय च नमो नमस्ताल्पाय च घेयाय च नमो हृदयाय च निवेश्याय च नमः काट्याय च गहरिष्ठाय च नमः सुख्याय च हर्त्याय च नमः पागुं सेव्याय च रस्याय च नमः रूप्याय च जोलोप्याय च नमः उर्व्याय च शोभ्याय च नमः परणाय च प्रणसदाय च नमः उदगुरुमाय च अभिन्दिते च नमः अखिन्दते च प्रखिन्दते च ईशुकृतभ्यो धनुः पृष्ठोदभ्यो नमो कृकेभ्यो देवानां गोपुरिदेभ्यो नमः विषेणुताकेभ्यो विषीणुताकेभ्यो अनिर्हेतेभ्यो द्राप्यन्ध सरस्वती दारिद्र्यहितां मासां प्रजनां पेखामं पशूनां भेरमे रूढमहु च न किञ्चन मत इमारुदय कौसे कपर्दिने क्षयदुराय प्रभरामहे मतिः यथा संसदे द्विपदे चतुष्पदे विश्वं पृष्ठे ग्रामे अश्विना नातुरं याते रुद्रशिवातनुहवे स्वाहा वेखजिं शिवः रुद्रश भेखजितया नो मृडजीवसे परिणो रुद्रशं हेतिरव्यक्तं परित्वेर्मति दूरमतिरघारो अवस्थिरा मध्यवस्थनुष मेढुष्टे वस्तु के तनय मृढुष्टं शिवोत सुमनं भव परमे वृक्षायुधं निधाय कृतिवशानमचार पिनाकं विभवदगहि विक्रीरिदं विलुप्तं नमस्तस्तु भगवः यास्ते सहस्रगुं हेतयो निमिषनिवपान्तं तं सहस्राणि सहस्रासु वाहवोस्तवं हेताहतासमिशन भगवः प्राचीनं मुखं कृध्य संख्यातां सहस्राणिं जीरुद्राधिभूम्यां तेखं गुं शस्त्रोजने वधन्मितनुषि अस्मिन् महत्वर्ण्यन्तरिक्षं भवादि तेखं गुं शस्त्रोजने वधन्मितनुषि नीलग्रीवासिदिकण्ठादिव गुं रुद्रोपस्थितं तेखं गुं शस्त्रोजने वधन्मितनुषि नीलग्रीवासिदिकण्ठः सर्वाधाचमाचर तेखं गुं शस्त्रोजने वधन्मितनुषि ॐ जय वृक्षेक्षुषिष्पञ्जराः नीलग्रीवाः विलुखिता तेखं गुं शस्त्रोजने वधन्मितनुषि जय भूतानां थे पतियो विशिखा कपर्दिनीं तेखं गुं शस्त्रोजने वधन्मितनुषि जय पंथां जे पंथां पृथिलक्ष्यं मेलावृतमायुध तेखं गुं शस्त्रोजने वधन्मितनुषि जे तीर्थानि प्रचरन्ति सुखास्तं निसङ्गणें तेखं गुं सहस्रयोजने तन्वधन्मान्तन्मसिः वधन्मनि तन्मसि जे अने खुंबे ध्यान्ति पात्रे खुंप्यवन्तु जय तेखं गुं शस्त्रोजने वधन्मनि तन्मसि ये एतावान् शम्भूया गुं शिष्य दुषा रुद्रवितस्तं तेखं गुं शस्त्रोजने वधन्मनि तन्मसि नमो अस्तरुद्रेभ्यं जे देवीं जेखामः वर्षमिखवतेभ्यं दश प्रचिर्दश दक्षिणदश प्रतिचिर्दशो दिचिर्दशुधाः तेभ्यं नमोऽस्तु ते नमन्तु ते नौ मृडन्तु ते यं दिश्वं याशनो दिशितमिखं यं भेदधामः नमो असुरुद्रेभ्यं जे अन्तरिक्षं जे कामः इखवः तेभ्यं दश प्रचिर्दश दक्षिणदश प्रतिचिर्दशो दिचिर्दशुधः तेभ्यं नमोऽस्तु ते नौ मृडन्तु ते यं दिश्वं याशनो दिशितमिखं यं भेदधामः नमो असुरुद्रेभ्यं जे प्रतिभां जे कामं इखवः तेभ्यं दश प्रचिर्दश दक्षिणदश प्रतिचिर्दशो दिचिर्दशोधाः तेभ्यं नमोऽस्तु ते नौ मृडन्तु ते यं दिश्वं याशनो दिशितमिखं यं भेदधामः ओम इति पंचमो अध्यायः। ओम श्री श्याम सदा शिव परिवार शिव पुत्र श्री गुणस्थित महामंत्र षष्ठांग ब्रह्मस्वामी।